ఓం శ్రీ గణేశాయ నమః. శివానందలహరి. కళాభ్యాం చూడాలంకృత శశికళాభ్యాం నిజతపః ఫలాభ్యాం భక్తేషు ప్రకటిత ఫలాభ్యాం భవతు మే. శివాభ్యామస్తోక త్రిభువన శివాభ్యాం హృది పునర్భవాభ్యాం ఆనంద స్ఫురతనుభవాభ్యాం నతిరియం. गलन्ते शम्भोत्वच्चरितसरितः किल्बिषरजो ढलन्ति धीकुल्या सरणिषु पतन्ति विजयता. दिशन्ति संसारभ्रमणपरितापोपशमनम् वसन्ति मच्चेतो ह्रदभुवि शिवानन्दलहरी. त्रयीवेद्यं हृद्यं त्रिपुरहारमाद्यं त्रिनयनं जटाभारोदारं चलदुर्गहारं मृगधरं महादेवं देवं मयि सदय भावं पशुपतिं चिदालम्बं साम्बं शिवमतिविडम्बं हृदि भजे. सहस्रं वर्तन्ते जगदि विबुधः क्षुद्रफलदा न मन्ये स्वप्ने वा तदनुसरणं तत्कृतफलम्. हरिब्रह्मादीनामपि निकटभाजामसुलभम् चिरं याचे शम्भो शिव तव पदाम्भोजभजनम्. स्मृतो शास्त्रे वैद्ये शकुनकविता गानफणितो पुराणे मन्त्रे वा स्तुतिनटनहास्येष्वचतुरः. कथं राज्ञं प्रीतिर्भवति मयि कोऽहं पशुपते पशु मां सर्वज्ञा प्रथितकृपया पालय विभो. घटो वा मृत्पिण्डो वाप्यनुरपि च धूमोऽग्निरचलः पटो वा तन्तुर्वा परिहरति किं घोरशमनम्. वृथा कण्ठक्षोभं वहसि तरसा तर्कवचसा पदाम्भोजं शम्भोर्भज परमसौख्यं व्रज सुधिः. मनस्ते पादाब्जे निवसतु वचस्तोत्रपणितो करच्छाभ्याच्चायं श्रुतिरपि कथा कर्णनविधो. तव ध्याने बुद्धिर्नयन युगलं मूर्तिविभवे पराग्रन्थान् कैर्वा परमशिव जाने परमतः. यदा बुद्धिः सुप्ता रजितमिति काचाश्मणिमणिः जैले पैष्टे क्षीरं भवति मृगतृष्णासु सलिलम्. तथा देवभ्रान्त्या भजति भवधन्यं जडजनो महादेवेशं त्वां मनसि च न मत्वा पशुपते. गभीरे कासारे विसति विजने घोरविपिने विशाले शैले च भ्रमति कुसुमार्धं जडमतिः. समर्प्येकं चेतः सरसिजउमानाथ भवते सुखेनावस्थातुं जन इह न जानाति किमहो. नरत्वं देवत्वं नरवनमृगत्वं मसकता वसुत्वं कीटत्वं भवतु विहगत्वादिजननम्. सदा तत्पादाब्जस्मरण परमानन्दलहरी विरासक्तं चेत् हृदयमिह किं तेन वपुषा. वटुर्वागेहि वा यतिरपि जटी वा तदितरो नरो वा यः कच्चिद्भवतु भव किं तेन भवति.
यदीयं हृत्पद्मं यदि भवदधीनं पशुपते तदीयस्त्वं सिंहो भवसि भवभारं च वहसि गुहायां गेहे वा बहिरपि वने वाद्रिशिखरे जले वा वह्नो वा वसतु वसतेह किं वद फलम् सदा यस्यैवान्तःकरणमपि सिंहो तव पदे स्थितं चेदोग्योऽसौ स च परमयोगी स च सुखी असारे संसारे निजभजन दूरे जडधिया भ्रमन्तं मामन्धं परमकृपया पातुमुचितम् मदन्यः को दीनास्तव कृपणरक्षादि निपुणः त्वदन्यः को वामे त्रिजगति शरण्यः पशुपते प्रभुस्त्वं दीनानां कलपरमबन्धुः पशुपते प्रमुख्योऽहं तेषामपि किमुत बन्धुत्वमनयोः त्वय्यैवाचिन्तव्याः शिव मदपराधाच्च सकलाः प्रयत्नात् कर्तव्यं मदवनमियं बन्धुसरणिः उपेक्षा नो चेत् किं न हरसि भवध्यानविमुखाम् दुरासा भूयिष्ठां विधिलिपिमसक्तो यदि भवान् शिरस्ताद्वैदात्रं न खलु सुवृत्तं पशुपते कथं वा निर्यत्नं करनखमुखेनैव लुलितम् विरञ्ची दीर्घायुः भवतु भवता तत्परशिरः चतुष्कं संरक्ष्यं सकलु भुवि दैन्यं लिखितवान् विचारः को वा मां विशद कृपया पाति शिवते कटाक्षा व्यापारः स्वयमपि च दीनावनपरः फलाद्वा पुण्यानां मयि करुणया वा त्वयि विभो प्रसन्नेऽपि स्वामिन् भवदमलपादाब्जयुगलम् कथं पश्येयं मां स्थगयति नमः सम्भ्रमजुषाम् निलिम्पानं श्रेणिर्निजकनकमाणिक्यमकुटैः त्वमेको लोकानां परमफलदो दिव्यपदवीम् वहान्तस्तन्मूलां पुनरपि भजन्ते हरिमुखाः कियाद्वा दाक्षिण्यं तव शिवमदासा च कियति कदा वा मद्राक्षं वहसि करुणापूरितदृशा दुरासा भूयिष्ठे धुरदीपगृहाद्वारघटके दुरन्ते संसारे दुरितनिलये दुःखजनके मदायासं किं शिव न व्यपनसि कस्योपकृतये वदेयं प्रीतिश्चेत्तव कृतार्था खलु वयम् सदा मोहाटव्यं चरति युवतीनां कुचगिरो नटत्यासा शेखा स्वटति झटिति स्वैरमभितः कपालिन् भिक्षो मे हृदयकपिमत्यन्तचपलम् दृढं भक्त्या भद्वा शिव भवदधीनं कुरु विभो धृतिस्तम्भाधारं दृढगुणनिबद्धां सगमनाम् विचित्रं पद्माढ्यं प्रतिदिवस सन्मार्गघटिताम् स्मरारे मच्चेतः स्फुटपटकुटिं प्राप्य विसदाम्
जयस्वामिन् चैत्या सह शिवगणैः सेवित विभो प्रलोभाद्यैर्आर्दाहरणपरतन्त्रोदनी गृहे प्रवेशोद्युक्तः सन्भ्रमति बहुधा तस्करपते इमं चेतच्चोरं कथमिह सङ्ख्ये इमं चेतच्चोरं कथमिह सहे शङ्कर विभो तवाधीनं कृत्वा मयि निरपराधे कुरु कृपाम् करोमि त्वत्पूजां सपदि सुखदो मे भव विभो विधित्वं विष्णुत्वं दिशसि खलु तस्याः फलमिति पुनश्च त्वं द्रष्टुं दिवि भुवि वहन् पक्षिमृगताम् अदृष्ट्वा तत्खेदं कथमिह सहे शङ्कर विभो कदा वा कैलासे कनकमणिसौधे सह गणैः वसन् शम्भोरग्रे स्फुटघटितमूर्धाञ्जलिपुटः विभो साम्ब स्वामिन् परमशिव पाहीति निगदन् विधातॄणां कल्पान् क्षणमिव विनेष्यामि सुखतः स्तवैर्ब्रह्मादीनं जय जय वचोभिर्नियमिनाम् गणानां केलिभिर्मदकलहमहोक्षस्य ककुदी स्थितं नीलग्रीवं त्रिनयनमुमोश्लिष्टवपुषम् कदा त्वं पश्येयं करधृतमृगं खण्डपरुषम् कदा वा त्वं दृष्ट्वा गिरिशतव भव्याङ्घ्रियुगलम् गृहीत्वा हस्ताभ्यां शिरसि नयने वक्षसि वहन् समाश्लिष्यघ्राया स्फुटजलजगन्धान् परिमलान् अलाभ्यां ब्रह्मादैर्दैर्मुदमनुभविष्यामि हृदये करस्ते हेमाद्रौ गिरिसन्निकटस्थे धनपतौ गृहस्थे स्वर्भुजामरसुरभिचिन्तामणिगणे शिरस्ते सीतांसौ चरणयुगलस्तेऽखिलशुभे किमर्थं दास्येऽहं भवतु भवदर्थं मम मनः सारूप्यं तव पूजने शिवा महादेवेति संकीर्तने सामीप्यं शिवभक्तिधुर्यजनता साङ्गच्च सम्भाषणे सालोक्यं सचराचरात्मकतनुध्याने भवानीपते सायुज्यं मम सिद्धमत्र भवति स्वामिन् कृतोऽस्म्यहम् त्वत्पादाम्बुजमर्चयामि परमं त्वां चिन्तयाम्यन्वहम् त्वामीशं शरणं व्रजामि वचसा त्वामेव याचे विभो वीक्षामे दिशु चाक्षुषीं सकरुणां दिव्यैश्चिरं प्रार्थिताम् शम्भो लोकगुरो मदीय मनः सौख्योपदेशं कुरु वस्त्रोद्धूतविदौ सहस्रकरता पुष्पार्चने विष्णुता गन्धे गन्धवहात्मतान्नपचने बहिर्मुखाध्यक्षता पात्रे काञ्चन गर्भतास्ति मयचे बालेन्दुचूडामणे शुश्रूषां करवाणि ते पशुपते स्वामिन् त्रिलोकी गुरो नालं वा परमोपकारकमिदं त्वेकं पशूनां पते पश्यन् कुक्षिगतान्
चराचरगणान् बाह्यस्ते तान् रक्षितुम् सर्वामर्त्या पलायनौषधमतिज्वालाकरं भीकरम् निक्षिप्तं गरलं गलेन गिलितं नोदेर्घणमेव त्वया ज्वालोग्रासकलमरातिभयदक्षेल्भः कथं वा त्वया दृष्टः किञ्च करे द्रुतः करतले किं पक्वजम्बुफलम् जिह्वायां निहितच्च सिद्धघटिका वा कण्ठदेशे मृतः किं ते नीलमणिर्विभूषणमयं शम्भो महात्मन् वद नालं वा सकृदेव देव भवतः सेवानतिर्वानुतिः पूजा वा स्मरणं कथाश्रवणमप्यालोकनं मादृशाम् स्वामिन्नस्थिरदेवतानुस्सरणायासेन किं लभ्यते का वा मुक्तिरितः कुतो भवति चेत् किं प्रार्थनीयं तदा किं ब्रूमस्तव साहसं पशुपते कस्यास्ति शम्भो भव धैर्यं चेदृशमात्मनस्थितिरियं चान्यैः कथं लभ्यते भ्रस्यद्देवगणं त्रस्सन्मुनिगणं नश्यत् प्रपञ्चं लयम् पश्यन्निर्भय एक एव विहर ध्यानन्दसान्द्रो भवान् योगक्षेमधुरन्धरस्य सकलश्रेयः प्रदोद्योगिनो दृष्टा मतोपदेशकृतिनो बाह्यान्तरव्यापिनः सर्वज्ञस्य दयाकरस्य भवतः किं वेदितव्यं मया शम्भो त्वं परमान्तरङ्ग इति मे चित्ते स्मराम्यन्वहम् भक्तो भक्तिगुणावृते मुदमृता पूर्णे प्रसन्ने मनः कुम्भे साम्ब तवाङ्घ्रिपल्लवयुगं संस्थाप्य संवित्फलम् सत्वं मन्त्रमुदीरयन् निज शरीरागारशुद्धिं वहन् पुण्याहं प्रकटीकरोमि रुचिरं कल्याणमापदयन् आम्नायां बुधिम् आदरेण सुमनः सङ्घुः समुज्जन्मनो मन्धानं दृढभक्तिरज्जुसहितं कृत्वा मथित्वा ततः सोमं कल्पतरुं सुपर्वसुरभिं चिन्तामणिं धीमताम् नित्यानन्दसुधां निरन्तररमा सौभाग्यमातन्वते प्राक्पुण्याचलमार्गदर्शितसुधामूर्तिः प्रसन्नः शिवः सोमसद्गुणसेवितो मृगधरः पूर्णस्तमो मोचकः चेतः पुष्करलक्षितो भवति चेदानन्दपाथो निधिः प्रागल्भ्येन विजृम्भते सुमनसा वृत्तिस्तदा जायते धर्मो मे चतुरङ्घ्रिकः सुचरितः पापं विना सङ्गतम् कामक्रोधमदादयो विगलिताः कालः सुखाविष्कृताः ज्ञानानन्दमघोषधिः सुफलिता कैवल्यनाथे सदा मान्ये मानसपुण्डरीकनगरे राजावतंसे स्थिते धीयन्त्रेण वचो घटेन कविता कुल्यापकुल्याक्रमै
रानित्यैश्च सदाशिवस्य चरिताम्भूरासि दिव्यामृतैः हुत्केदारयुता च भक्तिकलमा साफल्यमातन्वते दुर्भिक्षान्मम सेवकस्य भगवन् विश्वेत दुर्भिक्षान्मम सेवकस्य भगवन् विश्वेशभीतिः कुतः पापोत्पातविमोचनाय रुचिरैश्वर्ययाय मृत्युञ्जयः स्तोत्राध्याननतिप्रदक्षिणसपर्यलोकनाकर्णने जिह्वायं चित्तसिरुङ्गृहस्तनयनस्तोत्रैरहं प्रार्थितो मामाज्ञापयतन्निरूपया मुहुर्मामेव चः गाम्भीर्यं परिकापदं घनधृतिः प्राकार उद्यद्गुणः स्तोमस्याप्तबलं घनेन्द्रियचयो द्वाराणि देहस्थितः विद्यावस्तु समुद्धिरित्य किल सामग्री समेते सदा दुर्गाति प्रियदेव मामकमनो दुर्गे निवासं कुरु मा गच्छस्त्वमितस्ततो गिरीश भो मय्येव वासं कुरु स्वामिन् आदिकिरातमामकमनः कान्तारसीमान्तरे वर्तन्ते बहुशो मृगमदजुषो मात्सर्यमोहदयः तान् हत्वा मृगया विनोदरुचिता लाभं च सम्प्राप्यसि करलग्नमृगः करेन्द्रभङ्गो घनसार्धूलविकण्डनोस्तजन्तुः गिरिशो विसिदाकृतिश्च चेतः कुहरे पञ्चमुखोऽस्ति मे कुतोभिः छन्दस्याकसिकान्वितैर्द्विजवरैः संसेविते शाश्वते सौख्योपाधिनि खेदभेदिनि सुधासारैः फलैर्दीपिते चेतः पक्षिशिखामणे त्यजवृथा सञ्चारमन्यैरलम् नित्यं शङ्करपादपद्मयुगळे नीडे विहारं कुरु आकीर्णेन कराजिकान्तिविभवैः उद्युत्सुधा वैभवैः आधौ तेऽपि च पद्मरागललिते हंसव्रजैराश्रिते नित्यं भक्तिवधूगणैश्च रहसि स्वेच्छाविहारं कुरु स्थित्वा मानसराजहंस गिरिजानाथाङ्घ्रिसौधान्तरे सिंहध्यानवसन्तसङ्गिनि हृदा रामेघजीर्णच्छदाः स्रस्ता भक्तिलताच्चटा विलसिताः पुण्या प्रवालाश्रिताः दीप्यन्ते गुणकोरका जपवचः पुष्पाणि च सद्वासनाः ज्ञानानन्दसुधामरन्दलहरि संवित्फलाभ्युन्नतिः नित्यानन्दरसालयं सुरमुनिस्वाताम्बुजाताश्रयम् सच्चं सद्विजसेवितं कलुषहृत् सद्वासनाविष्कृतं शम्भुध्यानसरोवरं व्रजमनोहं शम्भुध्यानसरोवरं व्रजमनोहं सावतं सस्थिरम् किं क्षुद्राश्रयफल्वलभ्रमणसञ्जातश्रमं प्राप्यसि आनन्दामृतपूरिता हरपदाम्बुजालवालोद्यता स्थैर्योपघ्नमुपेच्छ भक्तिलतिका सैकोपशाखान्विता ऊर्चैर्मानसकायमानपटले आक्रम्य निष्कल्मषा नित्याभीष्टफलप्रदा भवतु मे सत्कर्म संवर्धिता।
सन्ध्यारम्भ विजृम्भितं श्रुतिशिरस्थानान्तराधिष्ठितं सप्रेमा भ्रमराभिराममसकृत् सद्वासनाशोभितं भोगेन्द्राभरणं समस्तसुमनः पूज्य गुणाविष्कृतम् सेवे श्रीगिरिमल्लिकार्जुनमहालिङ्गं शिवालिङ्गितं भृङ्गीच्छानटनोत्कटः करीमदग्राहे स्फुरन्माधवाः आह्लादो नादयितो महासितवपुः पञ्चेषु नाचादृतः सत्पक्षसुमनो वनेषु स पुनः साक्षान्मदीये मनो राजीवे भ्रमराधिपो विहरतं श्रीशैलवासी विभुः कारुण्यामृतवर्षिणीं घनविपद्ग्रीष्मच्छिदाकर्मठं विद्यासस्यफलोदयाय सुमनः संसेव्यमिच्छाकृतिम् नुच्चर्भक्तमयूरमद्रिनिलयं चिञ्चज्जटामण्डलम् शम्भो वाञ्छति नीलकन्धर सदा त्वां मे मनश्चातकः आकाशे नसिकी समस्तपणिनां नेत्रा कलापीनता अनुग्राहे प्रणवोपदेशनिनदैः केकितीये गीयते श्यामं शैलसमुद्भवाङ्गनरुचिं दृष्ट्वा नटन्तं मुदा वेदान्तोपवने विहाररसिकीं तं नीलकण्ठं भजे सन्ध्याघर्मदिनाचयो हरिकराघातप्रभूतानक द्वानो वारिजगर्जितं दिविशदां दृष्टिच्छटा चञ्चला भक्तानां परितोषबाष्पविततिर्वृष्टिर्मयूरी शिवा यस्मिन्नुज्ज्वलताण्डवं विजयते तं नीलकण्ठं भजे आज्यायामित तेजसे श्रुतिपदैर्वेद्याय साज्जायते विद्यानन्दमयात्मने त्रिजगत संरक्षणोद्योगिने ध्येयाय किल योभिः सुरगणैर्गेयाय मायाविने सम्यक् ताण्डव सम्भ्रमाय जटिने सेयं नतिः सम्भवे नित्याय त्रिगुणात्मने पुरजिते कात्यायनि श्रेयसे सत्यायादिकुटुम्बिने मुनिमनः प्रत्यक्षचिन्मूर्तये माया सृष्टि जगत्रमाया सकलं मायान्तसञ्चारिणे सायं ताण्डव सम्भ्रमाय जटिने सेयं नते सम्भवे नित्यं स्वोदरपोषणाय सकलानुद्दिश्य वित्ताशय व्यर्थं पर्यटनं करोमि भवतः सेवं न जाने विभो मज्जन्मान्तरपुण्यपाकबलतस्त्वं सर्वान्तरः तिष्ठसेव्यहितेन वा पशुपतिते रक्षणीयोऽस्महम् एको वारिजबान्धवः क्षितिनभो व्याप्तं तमो मण्डलम् भित्त्वालोचनगोचरोऽपि भवति त्वं कोटिसूर्यप्रभः वेद्यः किं न भवस्यहो घनतरं कीदृग्भवेन्मत्तमः तत्सर्वं व्यपनीय मे पशुपते साक्षात् प्रसन्नो भव हंसः पद्मवनं समिच्छति यथा नीलाम्बुदं चातकः एकः कोकनदप्रियं प्रतिदिनं चन्द्रं चकोरस्तथा
चेतो वाञ्छति मामकं पशुपते चिन्मार्गमृग्यं विभो गौरीनाथा भवत्पादाब्जयुगलं कैवल्यसौख्यप्रदम् रोदस्थो यहृतः श्रमेण पथिकच्छायान्तरो वृष्टितो भीतस्वस्थगृहं गृहस्थमतिर्धीनः प्रभुं धार्मिकम् दीपं सन्तमसाकुलच्च सिकिनं सीतावृतस्त्वं तथा चेतः सर्वभयापहं व्रजसुखं सिंहोः पदाम्बोरुहम् अङ्कोलं निजबीजसन्ततिः अयस्कान्तोपलं सूचिका साध्वी नैजविभं लता क्षितिरुहं सिन्धुस्वरिध्वल्लभम् प्राप्नोति ह यथा तथा पशुपतेः पादारविन्दद्वयम् चेतो वृत्तिरूपेच्च तिष्ठति सदा सा भक्तिरित्युच्यते आनन्दाश्रुतिरातनोति पुलकं नैर्मल्यताच्छादनम् वाचा शङ्खमुखैः स्थितैश्च जठरापूर्तिं चरित्रामृतैः रुद्राक्षैर्वसितेन देववपुषो रक्षं भवद्भावना पर्यङ्के विनिवेश्य भक्तिजननी भक्तार्भकं रक्षति मार्गावर्तितपादुका पशुपतेः रङ्गस्थकूर्चायते गण्डूषाम्बुनिषेचनं पुररिपोः दिव्याभिषेकायते किञ्चित् भक्षितमांसशेषकबलं नम्योपहारायते भक्तिं किं न करोत्यहो वचचरो भक्तावतंसायते वक्षस्थाडनमन्तकस्य कठिनापस्मारसंवर्धनम् भूभृत्पर्यटनं नमः सुरशिरः कूटीरसङ्घर्षणम् कर्मेदं मृदुलस्य तावकपदद्वन्द्वस्य गौरीपदे मच्चेतो मणिपादुका विहरणं सिंहो सदाङ्गीकुरु वक्षस्थाडनशङ्कया विचलितो वैवस्वतो निर्जराः कोटिरोज्ज्वलरत्नदीपकलिका नीराजनं कुर्वते दृष्ट्वा मुक्तिवधुस्तनोतु निभृता श्लेषं भवानीपते यच्चेतस्तव पादपद्मभजनं तस्येह किं दुर्लभम् क्रीडार्थं सृजसि प्रपञ्चमखिलं क्रीडामृगास्ते जनाः यत्कर्माचरितं मया च भवतः प्रीत्यै भवत्येव तत् सिंहो स्वस्य कुतूहलस्य करणं मच्चेष्टितं निश्चितम् तस्मान्नामकरक्षणं पशुपते कर्तव्यमेव त्वया बहुविधपरितोषभाष्पपूरा स्फुटपुलकाङ्कितचारुभोगभूमिं चिरपदफलकाङ्क्षि सेव्यमानां परमसदाशिवभावनां प्रपद्ये अमिदमुदमृतं मुहुर्दहन्तीं विमलभवत्पदगोष्ठमावसन्तीं सदय पशुपते सुपन्यपाकां मम परिपालय भक्तधेनुमेकां जडता पशुता कलङ्किता कुटिलचरत्वं च नास्ति मयि देव अस्ति यदि राजमौले भवदाभरणस्य नास्मि किं पात्रम् अर्हसि रहसि स्वतन्त्रबुद्ध्या परिवसितुं सुलभः प्रसन्नमूर्तिः अगणितफलदायकः प्रभुर्मे जगदधिको हृदि राजशेखरोऽस्ति आरूढभक्तिगुणकुञ्चितभावचाप
युक्तैः शिवस्मरणबाणगणैरमोघैः निर्जित्य किल्बिषरिपुं विजये सुधीन्द्रः आनन्दमावहते सुस्थिरराज्यलक्ष्मीम् ध्यानां जनेन समवेक्ष्य तमः प्रदेशं भित्त्वा महाबलिभिस्वरनाममन्त्रैः दिव्याश्रितं भुजगभूषणमुद्वहन्ति ये पादपद्ममिह ते शिवते कृतार्थाः भूधारता मुदवहाद्यादपेक्षया श्रीभूधार एव केमतः सुमते लभस्व केदारमाकलितमुक्तिमहोषधादीनां पादारविन्दभजनं परमेश्वरस्य आशापाशक्लेशदूर्वासनादि भेदोद्युक्तैर्दिव्यगन्धैरमन्दैः आशासाटिकस्य पादारविन्दं चेतः पेटिं वासितं मे तनोतु कल्याणीनं सरसि चित्रगतिं सवेगं सर्वेङ्गितज्ञमनघं ध्रुवलक्षणाढ्यं चेतस्तु रङ्गमधिरुह्याचरा स्मरारे नीतः समस्तजगतां वृषभाधिरूढः भक्तिर्महेशपदपुष्करमावसन्ति कादम्बिनीव कुरुते परितोषवर्षं सम्पूरितो भवति यस्या मनस्तटाकः तज्जन्म सस्यमखिलं सफलं च नान्यत् बुद्धिस्थिरा भवतु मीश्वरपादपद्मम् सक्तावधूर्विहरणीव सदा स्मरन्ति सद्भावना स्मरण दर्शन कीर्तनादि सम्मोहितेन शिवमन्त्रजपेन विन्ते सदुपचार विदेष्वनुबोधितां सुविनयां सुहृदं समुपाश्रितां मम समुद्धर बुद्धिमिमां प्रभो वरगुणेन नवोढवधूमिव नित्यं योगी मनः सरोजदल संचार क्षमस्त्वत्क्रमः सिंहो तेन कथं कठोरयमराड्वाक्षः कवाटक्षतिः अत्यन्तं मृदुलं त्वदङ्ग्रे युगलं हमे मनश्चिन्तयः एतर्लोचन गोचरं कुरु विभो हस्तेन संवाहये येष्यातेष जनिं मनोस्य कठिनं तस्मिन्नटानीतिः मद्राक्षैगिरिसीम्नि कोमलपदन्यासः पुरा व्यासितः नो चेदिव्यगृहान्तरेषु सुमनस्तल्पेषु वेद्यादिषु प्रायः सत्सु शिलातलेषु नटनं सिंहो किमर्थं तव किञ्चित् कालमुमामखे स भवतः पादारविन्दार्चनै कञ्चित् ध्यानसमाधिभिश्चनतिभिः कञ्चित् कथाकर्णनैः कञ्चिदवेक्षणैश्च नुतिभिः कञ्चित् दशामीदृशम् यः प्राप्नोति मुदा तदर्पितमना जीवन् समुक्तः खलु बाणत्वं वृषभत्वमर्दवपुषा भार्यात्वमार्यापते घोणित्वं सकिता मृदङ्गवहता चेत्त्वादिरूपं ददो त्वत्पादेन यनार्पणं च कृतवान् तद्देहभागो हरिः पूज्यात् पूज्यत्तरस्य एव हि न चेत् को वा तदन्योऽधिकः जननमृतियुतानां सेवया देवतानां न भवति सुकले स संशयो नास्ति तत्र
अजनीममृतरूपं साम्बमीशं भजन्ते या इह परमसौख्यं ते हि धन्या लभन्ते शिव तव परिचर्या सन्निधानाय गौर्या मम भव मम गुणधूर्यं बुद्धिकन्यां प्रदास्ये सकलभुवनबन्धो सच्चिदानन्दसिन्धो सदय हृदय गेहे सर्वदा संवसत्वम् जलधि मदन दक्षो नैव पातालभेदी न च वनमृगयायां नैव लुब्धः प्रवीणः असनकुसुमभूषवस्त्रमुख्यं सपर्यां कथय कथमहन्ते कल्पयानिन्दुमूले पूजा द्रव्यसमुद्धयो विरचिताः पूजां कथं कुर्महे पक्षे त्वं न च वाङ्किटे त्वमपि न प्राप्तं मया दुर्लभम् जाने मस्तकमङ्घ्रिपल्लवमुमुजानेन तेऽहं विभो नाज्ञातं हि पितामहेन हरिणा तत्त्वेन तद्रूपिणा असनं गरलं फणिकलापो वसनं चर्म च वाहनमहोक्षः मम दास्यसि किं किमस्ति शम्भो तव पादाम्बुजभक्तिमेव देहि यदा कृताम्भो निधिसेतुबन्धनः करस्तालादः कृतपर्वताधिपः भवानी ते लङ्घितपद्मसम्भवः तदा शिवार्चास्तव भावनाक्षमः नतिभिर्नुतिभिः स्वामी स पूजा विधिर्ध्यानसमाधिभिर्न तुष्टः धनुषा मुसलेन चाश्मभिर्वा वदते प्रीतिकरं तथा करोमि नतिभिर्नुतिभिस्त्वमी स पूजा विधिर्ध्यानसमाधिभिर्न तुष्टः धनुषा मुसलेन चाश्मभिर्वा वदते प्रीतिकरं तथा करोमि वचसा चरितं वदामि शम्भोः अहमुद्योगविदासु ते प्रसक्तः मनसा कृतिमीश्वरस्य सेवे शिरसा चैव सदा शिवं नमामि आद्या विद्या हृद्गता निर्गतासीत् विद्या हृद्गता त्वत्प्रसादात् सेवे नित्यं श्रीकरं तत्पदाब्जं भावे मुक्तिर्भाजनं राजमौलिम् दूरीकृतानि दुरतानि दुरक्षराणि दौर्भाग्यदुःखदुरहं कृति दुर्वचांसि सारं त्वदीयचरितं नितरां पिबन्तं गौरी स मामिह समुद्धर सत्कटाक्षैः सोमकलाधरमूला कोमलघनकन्धरे महामासि स्वामिनि गिरिजानाथे मामकहृदयं निरन्तरं रमताम् सारसनाते नयने तावेव करौ स एव कृत्यकृच्छः यायेयौ योगवर्गं पदतीक्षते सदार्चनं स्मरति अतिमृदुलौ मम चरणाः अतिकठिनं ते मनो भवानी सा इति विचिक्सां सत्यजा शिवकदमासीद्गरौ तथा प्रवेशः धैर्याङ्कुशेन निभृतं रभसादाकृष्य भक्तिशृङ्खलया पुरहरचरणालने हृदयमदेवं वदानचिद्यन्त्रैः प्रचरात्यभितः प्रगल्भवृत्या मदवानेश मनः करिगरीयान् परिगृह्यानयेन भक्तिरज्वा परमस्तानुपदं दृढन्नयामुम्
सर्वालङ्कारयुक्तं सरलपदयुतं साधुवृत्तं सुवर्णम् सद्भिसंस्तूयमानं सरसगुणयुतं लक्षितं लक्षणाढ्याम् उज्जद्भूषा विशेषमुपगतविनयां द्योतमानार्धरेखाम् कल्याणीं देवगौरी प्रिया मम कविता कन्यकां त्वं गृहणम् कल्याणीं देवगौरी प्रिया मम कविता कन्यकां त्वं गृहाणाम् इदन्ते युक्तां वा परमशिवकारुण्यजलधे गतौ तिर्यग्रूपं तव पदशिरोदर्शनधिया हरिब्रह्माणौ ते दिवि भुवि चरन्तौ श्रमयुतौ कथं शम्भो स्वामिन् कथय मम वेद्योऽसि पुरतः स्तोत्रेणालमहिं प्रवच्मिनं वृषा देवा विरञ्च्यादयः स्तुत्यानं गणना प्रसङ्गसमये त्वम् अग्रगण्यं विदुः माहात्म्याग्रविचारणप्रकरणे ध्यानातुषस्तोमवः धूतस्त्वां विदुरोत्तमोत्तमफलं शम्भो भवसेवकाः धूतस्त्वां विदुरोत्तमोत्तमफलं शम्भोः भवसेवकाः। ఇది శంకరాచార్య విరచిత శివానందలహరి స్తోత్రం సంపూర్ణం. सौन्दर्यलहरी शिवः सेत्यायुक्तो यदि भवति सेत्तः प्रभवितुं न चेदेवं देवो न खलु कुशलः स्पन्दितुमपि अतस्त्वामाराध्यां हरिहरविरिञ्चाधिभिरपि प्रणन्तुं स्तोतुं वा कथमकृतपुण्यः प्रभवति. ఇది శంకరాచార్యుల విరచిత సౌందర్యలహరి స్తోత్రం సంపూర్ణం. ఓం శాంతి శాంతి శాంతి. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే ప్లీజ్ లైక్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి.